भगवद्गीता। श्रीमद्भगवद्गीता। अथ त्रयोदशोऽध्यायः। अथ त्रयोदशोऽध्यायः। श्रीभगवानुवाच। श्रीभगवानुवाच। य एवं वेत्ति पुरुषं। य एवं वेत्ति पुरुषं। प्रकृतिं च गुणैः सह। प्रकृतिं च गुणैः सह। सर्वथा वर्तमानोऽपि। सर्वथा वर्तमानोऽपि। न स भूयोऽभिजायते। न स भूयोऽभिजायते। ॐ तत्सदिति। ॐ तत्सदिति। श्रीमद्भगवद्गीतासु। श्रीमद्भगवद्गीतासु। उपनिषत्सु। उपनिषत्सु। ब्रह्मविद्यायां। ब्रह्मविद्यायां। योगशास्त्रे। योगशास्त्रे। श्रीकृष्णार्जुनसंवादे। श्रीकृष्णार्जुनसंवादे। क्षेत्रक्षेत्रज्ञविभागयोगो नाम। क्षेत्रक्षेत्रज्ञविभागयोगो नाम। त्रयोदशोऽध्यायः। त्रयोदशोऽध्यायः।